ॐ हृषिकेशाय नमः। ॐ पद्मनाभाय नमः। ॐ अमरप्रभवे नमः। ॐ विश्वकर्मणे नमः। ॐ मनवे नमः। ॐ त्रष्टे नमः। ॐ स्तविष्ठाय नमः। स्तविराय ध्रुवाय नमः। ॐ अग्राहजाय नमः। ॐ शाश्वताय नमः। ॐ कृष्णाय नमः। ॐ लोहिताक्षाय नमः। ॐ प्रतर्दनाय नमः। ॐ प्रभुताय नमः। ॐ त्रिककुब्धाम्ने नमः। ॐ पवित्राय नमः। मंगलाय परस्मै नमः। ॐ ईशानाय नमः। ॐ प्राणदाय नमः। ॐ प्राणाय नमः। ॐ ज्येष्ठाय नमः। ॐ श्रेष्ठाय नमः। ॐ प्रजापतये नमः। ॐ हिरण्यगर्भाय नमः। ॐ भूगर्भाय नमः। ॐ माधवाय नमः। मधुसूदनाय नमः। ॐ ईश्वराय नमः। ॐ विक्रमिणे नमः। ॐ धन्विने नमः। ॐ मेधाविने नमः। ॐ विक्रमाय नमः। ॐ क्रमाय नमः। अमुत्तमाय नमः। ॐ दुराधर्षाय नमः। ॐ कृतज्ञाय नमः। ॐ कृतये नमः। ॐ आत्मपते नमः। ॐ सुरेशाय नमः। ॐ शरणाय नमः। ॐ शर्मणे नमः। ॐ विश्वरेक्षे नमः। ॐ प्रजाभवाय नमः। ॐ महे नमः अन्ये नमः। ॐ संवत्सराय नमः। ॐ व्यालाय नमः। ॐ प्रत्ययाय नमः। ॐ सर्वदर्शनाय नमः। ॐ अज्ञाय नमः। ॐ सर्वेश्वराय नमः। ॐ सिद्धाय नमः। ॐ सिद्धये नमः। ॐ सर्वादय नमः। ॐ अच्युताय नमः। ॐ वृषाकपये नमः। ॐ अमीयात्मने नमः। ॐ सर्वयोगविनिसृताय नमः। ॐ बसवे नमः। ॐ वसुमनसे नमः। ॐ सत्याय नमः। ॐ समात्मने नमः। ॐ संमिताय नमः। ॐ समाय नमः। ॐ अमोघाय नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ विश्वकर्मणे नमः। ॐ वृषाकृतये नमः। ॐ रुद्राय नमः। ॐ बहुशीर्षे नमः। ॐ बभ्रवे नमः। ॐ विश्वयोनये नमः। ॐ शुचिश्रवसे नमः। ॐ अमृताय नमः। ॐ शाश्वतस्थानवे नमः। ॐ वरारोहाय नमः। ॐ महातपसे नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वबुद्भानवे नमः। ॐ विश्वक्सेनाय नमः। ॐ जनार्दनाय नमः। ॐ वेदाय नमः। ॐ वेदविदे नमः। ॐ अभ्यङ्गाय नमः। ॐ वेदाङ्गाय नमः। ॐ वेदविदे नमः। ॐ कवये नमः। ॐ लोकाधिष्ठाय नमः। ॐ सुराध्यक्षाय नमः। ॐ धर्माध्यक्षाय नमः। आप इसको उसी में आगे में रख लीजिए ना, वो अथी पे बीच में, हाँ ऐसे करके रखिए। चलिए अब दीजिए। ओम धर्माध्यक्षाय नमः। ओम कृताज्ञाय नमः। कृताकृताय नमः। ओम चतुरात्मने नमः। ओम चतुर्व्यूहाय नमः। ओम चतुर्दंष्टाय नमः। ओम चतुर्भुजाय नमः। ओम भ्राजिष्णवे नमः। ओम भोजनाय नमः। ओम भोक्त्रे नमः। ओम सहिष्णवे नमः। ओम जगदादिजाय नमः। ओम अनघाय नमः। ओम विजयाय नमः। ओम जैत्रे नमः। ओम विश्वयोनये नमः। ओम पुनर्वसवे नमः। ओम उपेन्द्राय नमः। ओम वामनाय नमः। ओम प्रांशवे नमः। ओम अमोघाय नमः। ओम शुचये नमः। ओम मूर्छिताय नमः। ओम अतीन्द्राय नमः। ओम संग्रहाय नमः। ओम सर्गाय नमः। ओम धृतात्मने नमः। ओम नियमाय नमः। ओम यमाय नमः। ओम वेद्याय नमः। ओम वैद्याय नमः। ओम सदा योगिने नमः। ओम विरघ्ने नमः। ओम माधवाय नमः। ओम मधवे नमः। मतेन्द्रियाय नमः। ओम महामायाय नमः। महोत्साहाय नमः। महाबलाय नमः। महाबुद्धये नमः। ओम महावीर्याय नमः। ओम महाशक्तये नमः। ओम महाद्युतये नमः। मनिरुद्देश्य वपुषे नमः। ओम श्रीमते नमः। ओम अमीयात्मने नमः। महादृदृशे नमः। ओम महेश्वासाय नमः। महिभर्त्रे नमः। ओम श्रीनिवासाय नमः। ओम शतांगतये नमः। ओम अनिरुद्धाय नमः। ओम सुरानंदाय नमः।